नमस्कारः सर्वेभ्यः। स्वागतं कक्षां प्रति। पूर्णिमा भगिनी श्रूयते वा? नमस्कारः भगिनी, श्रूयते। धन्यवादः। अस्तु, वयम् आरम्भं कुर्मः। गुरुभ्यो नमः। 90 श्लोकपर्यन्तं वयं पठितवन्तः। अद्य सर्व अवशिष्टान् श्लोकान्, अवशिष्टानि सुभाषितानि सकृत् पठित्वा पुनस्मरणं कृत्वा समापयामः। 90 पर्यन्तम् अभवत् ह्यः। 91तमः श्लोकः। शरीरस्य गुणानाञ्च दूरमत्यन्तमन्तरं शरीरं क्षणविध्वंसी कल्पान्तस्थायिनो गुणाः। शरीरम् अस्ति अस्माकं, गुणाः अपि सन्ति। तयोः अन्तरं मध्ये, तयोः मध्ये शरीरस्य व्यक्तिः इत्युक्ते गुणाः भवन्ति एव, गुणाः सुगुणाः दुर्गुणाः एव। कियत् दूरम् इत्युक्ते दूरम् अत्यन्तम् अन्तरं शरीरस्य गुणानां च दूरम् अत्यन्तम् अन्तरम् अधिकम् अस्ति इति। कथमित्युक्ते शरीरं क्षणविध्वंसी, क्षणाभ्यन्तरे शरीरं नश्यति। वयं न जानीमः मृत्युः कदा आपतति इति। एवं क्षणाभ्यन्तरे नष्टं भवितुम् अर्हति शरीरं, किन्तु गुणाः यदि अस्मासु उत्तमगुणाः सन्ति कल्पान्तस्थायिनः, कल्पस्य कल्प इत्युक्ते कतिचन सहस्रवर्षाणि तावत् पर्यन्तमपि ते तिष्ठन्ति, अतः स्थायी इति। कल्पान्तपर्यन्तमपि तिष्ठन्ति, अतः कल्पान्तस्थायिनः गुणाः। अत्र आशयः एतावनेव, अस्मासु उत्तमगुणाः भवेयुः। शरीरं तु यदा कदापि नष्टं भवति, मृत्युः आगन्तुम् अर्हति। उत्तमाः गुणाः सन्ति चेत् जनाः स्मरन्ति तद् बहूनि वर्षाणि यावत् इति अर्थः अस्य। शरीरस्य गुणानां च दूरम् अत्यन्तमन्तरं शरीरं क्षणविध्वंसी, विध्वंसी इति नपुंसकलिङ्गं, कारणं शरीरम् इति नपुंसकलिङ्गम् अस्ति। अतः क्षणाभ्यन्तरे ध्वंसः, नाशः भवितुम् अर्हति, किन्तु गुणाः कल्पान्तस्थायिनः, कल्पान्तं यावत् स्थास्यन्ति, तिष्ठन्ति इति गुणाः। अतः उत्तमाः गुणाः सम्पादनीयाः इति भावः, आशयः। अग्रे गच्छामः। 92। शान्तितुल्यं तपो नास्ति न सन्तोषात् परं सुखं न तृष्णाया परो व्याधिर्न च धर्मोदया समः। तुल्यम् इत्युक्ते समानमिति, सदृशं समानमिति। तृष्णा आशा, व्याधिः रोगः। आदिः व्याधिः इति उच्यते, तत्र आयुर्वेदे आगच्छति। आदिः नाम मनोरोगः, व्याधिः शरीरस्य रोगः। शान्तितुल्यं तपः नास्ति न सन्तोषात् परं सुखं, सन्तोषात् परं सुखं नास्ति। अत्र अन्यत् इत्यर्थः परम् इत्यस्य। तृष्णायाः परः अन्यः व्याधिः नास्ति, दयासमः धर्मः नास्ति इति। अत्र पश्यन्तु, शान्तिसमं तपः, शान्त्या तिष्ठामः चेत् तदेव महत् तपः। अस्माकं तु झटिति कोपः आगच्छति, मनुष्यस्य स्वभावः, किन्तु तदेव महत् तपः, शान्त्या स्थितिः। सन्तोषेण स्थितिः एव महत् सुखं। सर्वदा सर्वोऽपि जनः सन्तोषेण स्थातुम् इच्छति, एतत् सुखं। ततः अन्यत् सुखं नास्ति। दुराशा एव महान् रोगः। अतः तृष्णायाः परः व्याधिः न, दयासमः पुण्यकार्यं न विद्यते। अन्येषु जीविषु प्राणिषु दयां दर्शयामः, करुणाम् अनुकम्पं दर्शयामः, तद् महत् पुण्यकार्यम्, उत्तमकार्यम् इति अत्र अस्मिन् श्लोके निरूपितमस्ति। अग्रे गच्छामः। शोकस्थानसहस्राणि भयस्थानशतानि च दिवसे दिवसे मूढम् आविशन्ति न पण्डितम्। शोकस्थानसहस्राणि नाम शतं, सहस्रं शोकस्थानं। शोकः इत्युक्ते दुःखं। बहूनि कारणानि भवितुम् अर्हन्ति दुःखस्य। अतः एकं न, द्वयं न, त्रयं न, दश न, शतम्, एवं बहूनि बहुविधानि भवन्ति। अतः शोकस्थानसहस्राणि भयस्थानशतानि च। सामान्यतः सहस्रं शतम् इति उक्तम्, एवम् एतावन्त् भवितुम् अर्हन्ति इति। एवं भयजनकस्थानानि अपि भवन्ति।
परन्तु एतत् सर्वं कस्य? यदि सः मूढः अस्ति, मूर्खमेव एतानि आविशन्ति। शोकः वा भवतु, भयं वा भवतु। यदि पण्डितः भवति, ज्ञानी भवति, सः शोकग्रस्तः न भवति, भयग्रस्तः न भवति इति तात्पर्यमत्र। मूढं दिवसे प्रतिदिनं नित्यं प्रतिपदं मूढम् आविशन्ति, तस्य आवृत्य तिष्ठन्ति, आक्रमणं कुर्वन्ति, न पण्डितं। पण्डितं न। पण्डितः चेत्, ज्ञानी चेत् सः तद् अवगच्छति, कथं तस्य निर्वहणं करणीयं, मेनेज् करणीयम् इति सः जानाति। अतः पण्डितं न आविशन्ति, मूर्खम् अज्ञानिनं ते आविशन्ति। कानि इत्युक्ते भयं, शोकः च। अतः अस्माभिः ज्ञानिभिः पण्डितैः भवितव्यम् इति अर्थः। शोकजनकाः सहस्रं विचाराः, भयजनकानि शतं विषयाः, विषयाः विचाराः समानार्थः। प्रतिदिनं मूर्खम् आक्रामन्ति, पण्डितं न आक्रामन्ति। मूर्खः अज्ञानी सः, अतः तस्य आक्रमणं भवति। अग्रे श्रुतिस्तु वेदो विज्ञेयो धर्मशास्त्रं तु वै स्मृतिः ते सर्वार्थेष्वमीमांस्ये ताभ्यां धर्मो हि निर्बभौ। ते सर्वार्थेषु अमीमांस्ये, पूर्वं मया विवरितमस्ति, पूर्वं गतकक्षायाम् एवम् अस्य विवरणं सर्वं दृष्टमस्ति। अमीमांस्ये, मीमांस्या इत्युक्ते चर्चा, मीमांसा चर्चा करणमिति। अमीमांस्ये तत्र चर्चा, वादः न कर्तव्यः इति। एवं श्रुतिस्तु वेदो विज्ञेयः, श्रुतिः एव वेदः इति ज्ञातव्यं। धर्मशास्त्रमेव स्मृतिः इति मन्तव्यं। मन्तव्यं, ज्ञातव्यं समानार्थः। ज्ञा इति धातुः, तत्र मन्तव्यम् इत्यत्र मन इति धातुः, मन्यते। मन ज्ञाने, मन्यते, मन्यते, मन्यन्ते, तस्य तव्यत् प्रत्यये मन्तव्यमिति भवति। मन्तव्यम्, अत्र ज्ञातव्यं, समानः अर्थः। वेदे स्मृतौ च प्रतिपादितानां विषये तत्र वादः, खण्डनं वा न कर्तव्यं, न करणीयं। तत्र केचन विषयाः उक्ताः भवन्ति, एवमेवं व्यवहरणीयम्, एवं करणीयम्, एवम् आचरणीयम्, एवं न आचरणीयम्। तत्र अस्माभिः वृथा वादः वा खण्डनं न कर्तव्यं, यतः ताभ्यां द्वाभ्यां शास्त्राभ्याम् एव धर्मः उत्पन्नः अस्ति, तदेव वयम् अनुसरामः। अतः तद्विषये पुनः वादः न कर्तव्यः। अतः एवं गुरवः उपदिशन्ति अस्मान्, एवमेवं करणीयं। तदर्थमपि एका उक्तिः अस्ति, पूर्वमपि मया श्रावितम् एतद्, आज्ञागुरूणां ह्यविचारणीया इति। अन्यसन्दर्भे आगच्छति अयं विषयः कुत्रचित् कथासु। गुरूणाम् आज्ञा, गुरवः इत्युक्ते माता पिता आचार्यः सर्वे गुरवः एव, तेषाम् आज्ञा पालनीया। ह्यविचारणीयम् इत्युक्ते अविचारणीय, हि अविचारणीय, यण्सन्धिः। तत्र विचारणं न कर्तव्यं, वादः न कर्तव्यः। ते यद् वदन्ति तत् श्रोतव्यं, तदनुगुणम् आचरणीयं, पालनीयम् इति तात्पर्यम्। अतः अत्र चर्चा वा वादः विवादः, कदाचित् वितण्डवादः इति वदामः, तत् न करणीयम् इति आशयः। पञ्चनवतिः श्लोकः। श्रुतिस्मृत्युदितं धर्मम् अनुतिष्ठन् हि मानवः। पूर्वतनश्लोके धर्मः इति आगतः, तस्यैव सम्बद्धम् इति वक्तुं शक्यते। इह कीर्तिमवाप्नोति प्रेत्य चानुत्तमं सुखम्। मानवः श्रुतिस्मृत्य उदितं धर्मम् अनुतिष्ठन् इह, इह इत्युक्ते इह लोके, अस्मिन् जन्मनि इत्यर्थः। इह लोकः इत्युक्ते अस्मिन्, इह इत्युक्ते वस्तुतः अत्र इत्यर्थः। अत्र नाम इह लोके कीर्तिम् अवाप्नोति, कीर्तिं प्राप्नोति इत्यर्थः। अव इति उपसर्गः, तत्र आप्नोति, अवाप्नोति, प्राप्नोति। प्रेत्य अनुत्तमं सुखं। प्रेत्य इत्युक्ते तत्र एवं अव्ययं, तत्र प्र ई ल्यप्, प्र उपसर्गः, ई धातुः, ल्यप् प्रत्ययः, प्रेत्य इति भवति। परलोके, मरणानन्तरं स्वर्गं वा नरकं वा कुत्रचित् गच्छेम वयं, पापपुण्यानुगुणम् अपूर्वं सुखं तत्र सः प्राप्नोति। सद्गतिः इति वदामः, तादृशं सुखं प्राप्नोति। यदि श्रुतौ उक्तान् विषयान्, स्मृतौ उक्तान् विषयान्, तादृशधर्मं पालयन्नेव यदि तिष्ठति मानवः, सः
इहलोके कीर्तिमाप्नोति प्राप्नोति अनन्तर मरणानन्तरमपि उत्तमं सद्गतिं प्राप्नोति इति तात्पर्यम्। एतत् सर्वम् एतादृशनिमित्तं वयम् उदाहरणानि पुराणादिषु एव पठितुं शक्नुमः। बह्व्यः कथाः श्रूयन्ते, एकैकस्यापि अनेकानि उदाहरणानि लभ्यन्ते। पूर्वजन्मनि कः आसीत्, किम् आसीत्, किमर्थमेवम् अभवत् अन्यजन्मनि इत्यादिकं बहुधा पठ्यते चेत्, विशिष्य स्कन्दपुराणे मया बहुधा पठितम्। एवम् अत्यन्त रमणीयाः कथाः तत्र दृश्यन्ते। अग्रे 96 श्लोकः। षड्दोषा पुरुषेणेह हातव्या भूतिमिच्छता निद्रातन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रताम्। पुरुषेण इत्युक्ते जनेन, महिला वा भवतु पुरुषः वा भवतु, जनेन इत्यर्थः। इह इत्युक्ते अत्र किं करणीयम्? भूतिम् इच्छता पुरुषेण षड्दोषाः हातव्याः। यः ऐश्वर्यम् इच्छति, सम्पत् इच्छति, तादृशः पुरुषः किं कुर्यात् इत्युक्ते तेन षट् दोषाः हातव्याः इत्युक्ते त्यक्तव्याः, त्याज्याः। एते ते षड् दोषाः इत्युक्ते निद्रा, तन्द्रा, भयं, क्रोधः, आलस्यं, दीर्घसूत्रता इति। निद्रा इत्युक्ते रात्रौ निद्रा न करणीया वा इति तथा प्रश्नः न। सदा निद्रां करोति चेत् सः अलसः भवति अथवा तस्य कार्यं नश्यति। अतः तथा निद्रा इत्यस्य तात्पर्यम् अत्र मनुष्यस्य तु निद्रा आवश्यकी। निद्रा, तन्द्रा, भयं, क्रोधः, आलस्यं, दीर्घसूत्रता। दीर्घसूत्रता इत्युक्ते श्वः करोमि कार्यम्, अग्रे नयामि, अनन्तरं करोमि, श्वः करोमि, परश्वः, एवम् आलस्येन कार्याणि पार्श्वे संस्थापयामः, तस्य दीर्घसूत्रता इति उच्यते। अग्रे सरलमस्ति। 97 सजीवति गुणा यस्य धर्मो यस्य च जीवति गुणधर्मविहीनस्य जीवनं निष्प्रयोजनम्। एतदपि उक्तमस्ति। यस्य गुणाः जीवन्ति सः वस्तुतः जीवति। सः जीवति, यस्य गुणाः वस्तुतः जीवन्ति। एवं पश्यन्तु, यः सद्गुणवान् अस्ति तेन येन कृतानि पुण्यकार्याणि जीवन्ति सः वस्तुतः जीवति। अतः मरणानन्तरमपि तं जनाः स्मरन्ति। सः वस्तुतः मरणानन्तरमपि जीवति इति तात्पर्यम्। गुणैः धर्मेण च रहितस्य जीवनं सर्वथा निरर्थकं भवति। यः गुणहीनः अस्ति, सद्गुणः तस्मिन् नास्ति, यः धर्महीनः अस्ति, तस्य जीवनं निष्प्रयोजनं। धर्महीनः इत्युक्ते यः पुण्यकार्यं न कृतवान् इत्येव तत्र तात्पर्यम् इति अग्रे गच्छामः। सत्यं ब्रूयात् प्रियं ब्रूयान्न ब्रूयात् सत्यमप्रियं प्रियं च नानृतं ब्रूयादेष धर्मः सनातनः। सत्यं ब्रूयात्, सत्यं वक्तव्यं, प्रियं ब्रूयात्, प्रियं वक्तव्यं, न ब्रूयात्, न वक्तव्यं। किं न वक्तव्यं? न ब्रूयात् सत्यम् अप्रियम्, अप्रियं सत्यं न ब्रूयात्, अप्रियं सत्यं न वक्तव्यं, प्रियं च नानृतं ब्रूयात्, प्रियं वक्तव्यं किन्तु अनृतं न वक्तव्यम्। अनृतम् इत्युक्ते असत्यं, ऋतम् इत्युक्ते सत्यं। तत्र आगच्छति ऋतं वदिष्यामि सत्यं वदिष्यामि इति मन्त्रे आगच्छति। ऋतम् इत्युक्ते सत्यम्, अनृतं न वक्तव्यं तत्र। एवं च एषः सनातनः धर्मः, नाम सार्वकालिकः। सनातनः इत्युक्ते सदा सार्वत्रिकनियमः, शाश्वतः धर्मः एषः। अतः सत्यमेव वक्तव्यम्, अप्रियं न वक्तव्यं, प्रियं वक्तव्यं, प्रियं वक्तव्यमिति कारणतः असत्यं न वक्तव्यम्। एषः सनातनः धर्मः। सत्येन धार्यते पृथ्वी, सत्येन तपते रविः, सत्येन वायवो वान्ति, सर्वं सत्ये प्रतिष्ठितम्। सर्वस्यापि सत्यमेव अतएव वदामः सत्यमेव जयते इति। एकैकस्य संस्थायाः अथवा
बहु एक ध्येयवाक्यानि भवन्ति अहर्निशं सेवामहे सत्यमेव जयते विद्याधनं सर्वधनप्रधानम् एवं धर्मो रक्षति रक्षितः इत्यादयः तथैव अत्र सत्यमेव जयेत सत्यमेव सर्वस्य मूलं सर्वं सत्ये प्रतिष्ठितं नाम निहितम् अस्ति स्थापितम् इति वक्तुं शक्यते सत्येन पृथ्वी धार्यते सत्येन तपते रविः रविः इत्युक्ते सूर्यः तपते तापं ददाति सः तापकः सूर्यः अतः एव तस्य नाम तपनः इत्यपि अस्ति तपनः इति सत्येन वायवः वान्ति सर्वं सत्ये प्रतिष्ठितं सरलम् अस्ति अग्रे गच्छामः अग्रे सत्सङ्गः केशवे भक्तिः गङ्गाम्बसि निमज्जनम् असारे खलु संसारे त्रीणि साराणि भावयेत् त्रीणि साराणि जीवने कानि तानि त्रीणि साराणि इत्युक्ते सत्सङ्गः नाम सज्जनसहवासः सत्सङ्गः सज्जनसहवासः सत्पुरुषाणां सहवासः सत् इत्युक्ते सज्जन सन् सन्तौ सन्तः इति केशवे भक्तिः नाम दैवे विष्णौ वा कुत्रापि भक्तिः गङ्गाम्भसि निमज्जनं निमज्जनम् इत्युक्ते अवगाहनं गङ्गाम्भसि अम्बः इत्युक्ते जलं गङ्गाजले निमज्जनम् एवं च असारे खलु संसारे साररहिते अस्मिन् प्रपञ्चे संसार इत्युक्ते बहुवारम् उक्तमस्ति मया संसारः इत्युक्ते न अस्माकं फ्यामिलि कुटुम्बम् इति न अर्थः प्रपञ्चः इत्यर्थः अतः इह संसारे खलु दुस्तारे इति तत्र स्तोत्रमस्ति संसारे इत्युक्ते प्रपञ्चे इत्यर्थः त्रीणि साराणि भावयेत् एतानि त्रीणि साराणि चिन्तनीयानि अथवा कर्तव्यानि इत्यर्थः कानि इत्युक्ते सज्जनानां सहवासः दैवे भक्तिः गङ्गाजले निमज्जनम् एतत्त्रयं करणीयम् इति तात्पर्यम् अग्रे गच्छामः सदा प्रसन्नं मुखमिष्टवाणी प्रायः गत सप्ताहे अथवा प्रगत सप्ताहे एव एते श्लोकाः सामान्यतः पठिताः अस्माभिः एषु दिनेषु अतः स्मरणं स्यादेव तथापि एकवारं पठामः पुनः सदा प्रसन्नं मुखमिष्टवाणी सुशीलता च स्वजनेषु सख्यं सतां प्रसङ्गः कुलहीनहानिः चिह्नानि देहे त्रिदिवस्थितानाम् इति चन्द्रिकायाः आरम्भ दाशायां चिह्नानि देहे नरकस्थितानाम् इति आसीत् अत्र त्रिदिवस्थितानाम् इति नाम स्वर्गे स्थितानां देहे चिह्नानि नाम लक्षणानि इति अत्र अर्थः सतां प्रसङ्गः इत्युक्ते अत्रापि सत्सङ्गः इति पूर्वतने श्लोकात् प्रसङ्गः इति सज्जन सहवासः इत्यर्थः प्रसन्नम् इत्युक्ते हर्ष सन्तोषयुक्तं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये इति पठामः वयं सदा प्रसन्नं मुखम् इष्टवाणी सुशीलता स्वजनेषु सख्यं सतां प्रसङ्गः कुलहीनहानिः चिह्नानि देहे त्रिदिव स्थितानां सर्वदा प्रसन्नं वदनं सन्तोषयुक्तं मुखं प्रियं वचनम् इष्टवाणी इत्यस्य प्रियं वचनं सुशीलता उत्तमः सुष्ठु शीलम् उत्तमः स्वभावः स्वजनेषु मित्रता सख्यं फ्रेंडशिप इति वदामः मैत्री सतां प्रसङ्गः सज्जनानां सहवासः कुलहीनहानिः कुलहीनस्य असम्बन्धः हानिः इत्युक्ते तेन सह सम्बन्धः न एते सर्वेपि शरीरे स्वर्गे स्थितानां शरीरे चिह्नानि भवन्ति अग्रे गच्छामः व्यधिकशतम् सन्तोषस्त्रिषु कर्तव्यः स्वदारे भोजने वने त्रिषु चैव न कर्तव्यो अध्ययने जपदानयोः त्रिषु विषयेषु सन्तोषः करणीयः कर्तव्यः कुत्र इत्युक्ते स्वदारे द्वार इत्युक्ते पत्नी भोजने वने त्रिषु सन्तोषः नाम तृप्तिः न कर्तव्यः कुत्र इत्युक्ते अध्ययने जपे दाने च तन्नाम अध्ययनं समाप्तम् इति नास्ति तृप्तिः अभवत् मम अध्ययनं पर्याप्तं समाप्तम् इति नास्ति जपतपादिकं
पर्याप्तमिति नास्ति, दानमपि तथा नास्ति, यावत् कृतं चेदपि तद् न्यूनमेव, तत्र तृप्तिः न भवेत्, सन्तोषः न भवेत् इति तात्पर्यं। त्रिषु सन्तोषः कर्तव्यः, त्रिषु सन्तोषः न कर्तव्यः, न करणीयः। पत्न्यां भोजने अरण्ये च आनन्दः अनुभोक्तव्यः, तृप्तिः अनुभोक्तव्या, किन्तु अध्ययनविषये, जपविषये, दानविषये च सन्तोषः न कर्तव्यः। यथा यथा स्वाध्यायम् अध्ययनं कुर्मः तथा तथा अस्माकं ज्ञानं वर्धते। अतः इदानीमपि वयं कक्षायां किञ्चित् शृणुमः, किन्तु तद् पुनः पुनः मननं, पुनरपि पुस्तकस्य अवलोकनं, ग्रन्थानाम् अवलोकनं, कोशस्य अवलोकनं क्रियते चेत् ते विषयाः किञ्चित् स्मरणे तिष्ठन्ति, बुद्धिस्थं भवति, ज्ञानमपि वर्धते सहजया। अतः स्वाध्यायः यावदधिकः भवति तावद् अस्माकं ज्ञानं भवति। अत्र तृप्तिः न कर्तव्यः, एतेषु त्रिषु कदापि तृप्तिः न भवेत्। कुत्र इत्युक्ते अध्ययने, जपे, दाने च। अग्रिमम्, समुद्रावरणा भूमिः, प्राकारावरणं गृहं, नरेन्द्रावरणो देशः, चरित्रावरणा स्त्रियः। समुद्रावरणा भूमिः नाम भूमेः आवरणं, यत् गृहम् इत्युक्ते गृहात् बहिः किञ्चन काचित् भित्तिः भवति, वयं काम्पौण्ड् इति वदामः, किञ्च अस्माकं गृहस्य रक्षणम्, एवं तावत्पर्यन्तम् अस्माकं गृहमिति। तथैव समुद्रावरणा भूमिः, भूमिः समुद्रैः आवृता भवेत्, गृहं प्राकारैः आवृतं भवेत्, देशः नरेन्द्रेण आवृतः स्यात्, स्त्रियः चारित्रेण उत्तम स्वशील उत्तमसंस्कारैः आवृताः भवेयुः, अर्थात् सुशीलाः भवेयुः इति तात्पर्यम्। एवं भूमिः, गृहं, देशः, स्त्रियः। अग्रिममस्ति सर्पक्रूरः खलक्रूरः, सर्पात् क्रूरतरः खलः, मन्त्रौषधिवशः सर्पः, खलः केन निवार्यते। सर्पः अपि क्रूरः, खलः, खलः इत्युक्ते दुष्टः, सः अपि क्रूरः, किन्तु उभयोर्मध्ये कः अधिकः क्रूरः इत्युक्ते खलः एव, दुष्टः एव अधिकः क्रूरः इति अत्र कविः वदति। सर्पात् क्रूरतरः, क्रूरतरः इत्युक्ते अधिकः क्रूरः इत्यर्थः। खलः, यतः कारणं वदति, सर्पः तु मन्त्रोषधिवशः, मन्त्रेण वा औषधिना वा सः वशीकर्तुं शक्यः, किन्तु खलः केन निवारयितुं शक्यः, केन निवार्यते, केनापि निवारयितुं न शक्यः, दुष्टः एव अधिकः क्रूरः इति। दुष्टस्य निन्दनमत्र, कुत्रचित् विद्याप्रशंसा भवति, सज्जनप्रशंसा भवति, दुष्टनिन्दा भवति, तथैव अत्र दुष्टनिन्दनम् अत्र निरूपितमस्ति। दुष्टः केनापि वशीकर्तुं न शक्यः, निवारयितुम् अशक्यः इति अस्ति। अतः सर्पः एव वरम्। एतस्यैव प्रकारान्तरश्लोकः अस्ति। सर्पदुर्जनयोर्मध्ये वरं सर्पो न दुर्जनः, सर्पो दशति कालेन दुर्जनस्तु पदे पदे। अयमेव विषयः, किन्तु प्रकारान्तरेण तत्र अन्य श्लोके कुत्रचित् सर्पदुर्जनयोर्मध्ये वरं सर्पो न दुर्जनः इत्यपि भवतां नीतिचन्द्रिकायां नास्ति एतद्। एवमेव अयं विषयः समानः अस्ति इत्यतः श्रावयितुम् इच्छामि। सर्पः दुर्जनः, अनयोर्मध्ये, एतयोः द्वयोर्मध्ये सर्पः वरं, सर्पः श्रेष्ठं, वरं सर्पो न दुर्जनः, दुर्जनः न वरं। कारणं सर्पदुर्जनयोर्मध्ये वरं सर्पो न दुर्जनः, सर्पो दशति कालेन, सर्पः कदाचित् दशति, दुर्जनस्तु पदे पदे, पदे पदे दशति इत्यर्थः। दशति इत्युक्ते साक्षात् दंश इति अर्थः, न पीडयति इत्यर्थः। दुर्जनः पदे पदे पीडयति इति सुन्दरः श्लोकः, दुष्टस्य दुष्टनिन्दा इति। अग्रिमश्लोकः 5,100। सर्वे तस्यादृता धर्मा यस्यैते त्रय आदृताः, अनादृतास्तु यस्यैते सर्वास्तस्या फलाक्रियाः। एवमस्ति। अफलाः इत्युक्ते असफलाः। यः अत्र त्रयः इति अस्ति,
यस्य एते त्रयः आदृताः इति। त्रयः जनाः सन्ति। यः त्रीन् आदरेण गौरवेण पश्यति तस्य सर्वाणि कार्याणि फलन्ति। यः न करोति तस्य अनादरं करोति तस्य सर्वाणि क्रियाणि अफलानि भवन्ति, न फलन्ति इति तात्पर्यं। यः मातरं पितरम् आचार्यं च, यस्यैते त्रयः माता पिता गुरुः आदरेण पश्यति सर्वे धर्माः तस्मिन् जने गौरवं जनयन्ति। यः जनः एतेषां त्रयाणाम् आदरं न करोति, गौरवेण न पश्यति, सः तेन क्रियमाणानि सर्वाणि कार्याणि असफलानि, यशस्वीनि न भवन्ति, फलानि न भवन्ति इत्यर्थः। अतः ते त्रयः आदर्तव्याः। के इत्युक्ते माता पिता गुरु आचार्यः। अग्रिमश्लोकः। सर्वं परवशं दुःखं सर्वम् आत्मवशं सुखम् एतद्विद्यात् समासेन लक्षणं सुखदुःखयोः। सुखदुःखयोः लक्षणं वयं डेफिनेशन् इति वदामः। सुखस्य लक्षणं किं, दुःखस्य लक्षणं किम् इत्युक्ते सर्वं परवशं दुःखं सर्वम् आत्मवशं सुखम्। सुखं सर्वम् अस्मदधीनमस्ति। एतद्विद्यात् समासेन, समासेन इत्युक्ते संक्षेपेण। समासेपि विग्रहवाक्यं समासः इति भवति। विग्रहवाक्यं क्रियते चेत् दीर्घं भवति, समासः इत्युक्ते संक्षेपेण, तदा समासेन इति। संक्षेपेण एतद् विद्यात्, एतद् ज्ञातव्यं। किं ज्ञातव्यं? सुखस्य लक्षणं दुःखस्य लक्षणम् इत्युक्ते बहु विस्तरेण वयं वक्तुं न गच्छामः। यथा श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिभिः परोपकार पुण्याय पापाय परपीडनं ग्रन्थेषु बहवः विषयाः उक्ताः सन्ति, सर्वम् अर्धश्लोकेन अहं वदामि इति तत्र अवदत्सः। किं नाम? परोपकारः पुण्याय पापाय परपीडनं। भिन्नभिन्नकथाभिः, कथानां द्वारा परोपकारः कृतः चेत् पुण्यं भवति, सद्गतिः भवति, परपीडनं चेत् पापं भवति इति बहु सन्दर्भेषु कथाद्वारा तत्र दर्शयन्ति। तथा अत्रापि सुखं सुखं दुःखं कथम् इत्युक्ते एकेन वाक्येन एकेन पदेन वक्तव्यं चेत् एतद्विद्यात् समासेन, संक्षेपेण एतद् विद्यात्, जानीयात्, ज्ञातव्यम् इत्यर्थः। अन्याधीनता सर्वदा दुःखप्रदा एव। यत्र तः सर्वं परवशं दुःखं, यत्र पराधीनता नास्ति तत्र सुखं भवति। सुखदुःखयोः संक्षेपतः एतत् लक्षणम्। अस्माकं सर्वदापि अतः वदन्ति दुःखस्य कारणम् अहं न भवामि, अन्यः एव भवति, अथवा अन्यत् किमपि वस्तु वा अन्यत् किमपि, ततः अस्माकं दुःखं भवति। एतत् सर्वेपि एवमेव चिन्तयन्ति। अतः सुखस्य दुःखस्य कारणं वयं न भवामः, अन्ये भवन्ति। अतः तत् न, तथा न चिन्तनीयम् इति अत्र तात्पर्यं। तत् दुःखकारणं न स्यात्। अस्तु, एतत् दुःखस्य लक्षणम् उक्तम्। अग्रे गच्छामः। सप्ताधिकशतं। सहसा विदधीत न क्रियाम् अविवेकः परमापदां पदम् वृणते। तत्र वृणते इति पूर्वमपि मया उक्तमासीत्। विमृश्य कारिणं गुणलुब्धा स्वयमेव सम्पदः। अत्यन्तं प्रसिद्धः श्लोकः, एतत् सर्वं जानन्ति। सहसा विदधीत न क्रियामिति। कदाचित् एतत् मया पूर्वम् उक्तं वा न स्मरामि। काचित् कथा आगच्छति। एका शिशुं पालयति माता। तत्र शिशुं त्यक्त्वा सा जलमानेतुं गच्छति। तत्र अनन्तरं सर्पस्य नकुलस्य च एवं भवति। सर्पं एषः मारयति। एवम् अज्ञानेन सर्पः एव मम शिशुं मारितवान् इति मत्वा सर्पं मारयति इति प्रायः सर्वासु भाषासु एषा कथा अस्ति इति चिन्तयामि। किञ्चन गीतमपि अस्ति तदर्थं कन्नडभाषायाम्। अतः सहसा विदधीत न क्रियाम् इत्यस्य तदुदाहरणं तत्र दर्शयन्ति। जानीयुः भवन्तः। अस्तु, क्रियां सहसा न विदधीत, न करणीयं झटिति, नाम विचिन्त्य कर्तव्यम् इत्यर्थः।
विचिन्त्य कर्तव्यम् इत्युक्ते यथा पूर्वम् एकस्मिन् श्लोके आसीत् दीर्घसूत्रता षड्दोषा पुरुषेणैव हातव्या भूतिमिच्छता इति। अहं श्वः करोमि श्वः करोमि श्वः करोमि चिन्तनमेव न प्रचलति चेत् एकवर्षपर्यन्तमपि तदपि सम्यक् न, किन्तु झटिति अत्र सहसा विदधीत न क्रियामिति अत्र तथा तात्पर्यम्। क्रियां सहसा न विदधीत न करणीयं, सहसा इत्युक्ते झटिति शीघ्रं चिन्तयित्वा करणीयम्। यतः अविवेकः, अविवेकः नाम न विवेकः अविवेकः, परमापदां पदम् अविवेकेन अविचिन्त्य कुर्मः चेत् आपत् कष्टम् आगन्तुम् अर्हति, आपतति। अतः यः विमृश्य कार्यं करोति, विचिन्त्य कार्यं करोति, विमृश्यकारिणं, विमृश्यकारिन् शब्दः, विमृश्यकारी विमृश्यकारिणौ विमृश्यकारिणः, यः विमृश्य करोति सः विमृश्यकारी, तं गुणलुब्धाः सम्पदः स्वयमेव वृणते। गुणेषु इच्छुकाः लोभिनः सम्पदः ये सन्ति ते स्वयमेव तस्य समीपम् आगच्छन्ति। अतः विचिन्त्य कार्यं कर्तव्यम् इत्येव अत्र तात्पर्यम्। ऐश्वर्यम् अन्विष्य गन्तव्यं नास्ति, स्वयमेव अस्माकं समीपम् आगच्छति। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः, तीर्थं फलति कालेन सद्यः साधु समागमः। साधूनां दर्शनं, सज्जनानां दर्शनं पुण्यं, पुण्यकार्यं, तीर्थभूता हि साधवः, यतः साधवः सज्जनाः ते एव तीर्थभूताः, तीर्थम् इव पवित्रम् इव। तीर्थं फलति कालेन, तीर्थं क्षेत्रं वयम् अटामः कालेन, किञ्चित् कालानन्तरं तस्य फलं प्राप्यते, किन्तु साधु समागमः सज्जन सहवासः तु झटिति शीघ्रमेव पुण्यप्राप्तिः भवति इति अत्र तात्पर्यम्। सज्जनाः तीर्थक्षेत्र सदृशाः, तीर्थदर्शनेन दीर्घकालानन्तरं पुण्यं प्राप्यते, उत्तमजनानां मेलनेन शीघ्रमेव पुण्यप्राप्तिः भवति। अग्रे गच्छामः। नमाधिक शतं सुजीर्णमन्नं सुविचक्षणः सुतः, सुशासिता स्त्री नृपतिः सुसेवितः, सुचिन्त्य चोक्तं सुविचार्य यत्कृतं, सुदीर्घकालेऽपि न याति विक्रियाम्। सर्वत्र पश्यतु, सुजीर्णं, सुशासिता, सुचिन्त्य, एवम् अक्षराणि पुनः पुनः आवृत्तानि। विचक्षणः इत्युक्ते बुद्धिमान् इत्यर्थः, सुविचार्य सम्यक् विचिन्त्य। अतः सुभाषितं, सुष्ठुभाषि, सु इत्युक्ते उत्तमम् इति तत्र, अत्र सुविचार्य इत्युक्ते सम्यक् आलोच्य, तथैव सुभाषितम् इत्युक्ते सुष्ठु उत्तमं भाषितम् इति। एतत् सन्दर्भे एकं स्मरामि, स्वागतम् इति वयं वदामः, कदाचित् अस्माकं प्रादेशिकभाषायां, विशेषः अन्यभाषासु अहं न जानामि, कन्नडभाषायां स्वागतं सुस्वागतम् इति वदन्ति, परन्तु संस्कृते सुस्वागतम् इति न भवति, केवलं स्वागतम् इत्येव वक्तव्यम्। आल्रेडी तत्र सु इति अस्ति, सु आगतम् इति सन्धिः, सु आगतं यण् सन्धिः स्वागतम् इति भवति। सुस्वागतम् इत्युक्ते पुनरुक्तिः भवति, अत्र सु इति द्विवारं भवति, अतः तत्र केवलं स्वागतम् इत्येव वक्तव्यम्। उत्तमम् आगमनं भवताम् इति। सुजीर्णम् अन्नं, सुविचक्षणः सुतः, सुशासिता स्त्री, उत्तमः नृपतिः सुसेवितः, सुविचिन्त्य उक्तम्, इदानीमपि सहसा विदधीत न क्रियामिति आगतं पूर्वं, सुविचार्य कृतम्, एतत् सर्वमपि सुदीर्घकाल अनन्तरमपि विक्रियां न याति, अन्यथा न भविष्यति, सम्यक् विचिन्त्य कृतं सम्यक् एव भविष्यति इति तात्पर्यम्। अग्रे गच्छामः। शततमः श्लोकः। सुभिक्षं कृषके नित्यं नित्यं सुखमरोगिणः, भार्याभर्तुः प्रिया यस्य तस्य नित्योत्सवं गृहम्। यः कृषकः अस्ति स तु धान्यं सदा वर्धयति। वयं चेत् तत्र प्रोविजन् शाप् गत्वा आपणं गत्वा वयम् आनयामः, किन्तु यः कृषकः अस्ति तस्य गृहे सर्वदा धान्यं सञ्चितं भवति।
अतः तेन तदर्थम् अटनीयं नास्ति, अन्यत्र गन्तव्यं नास्ति, तस्य भोजने क्लेशः नास्ति, सदा सुभिक्षमेव। यस्य रोगः नास्ति, यः आरोग्यवान् वर्तते, तस्य प्रतिदिनं सुखमेव। एतत्तु अस्मिन् काले नितराम् अन्वेति। यस्य आरोग्यसम्पत् अस्ति स एव भाग्यवान् वस्तुतः। एवं च भर्तुः भार्या प्रिया, यस्य भर्तुः, यस्य तत्र भर्तुः इत्यस्य वल्लभस्य वा पत्युः इति वक्तुं शक्यते, पर्यायपदं। भार्या पत्नी सा प्रिया भवति, तस्य नित्योत्सवं गृहे नित्योत्सवम् इति प्रतिदिनमपि उत्सवः एव, सन्तोषवातावरणं भवति इत्यर्थः। सुलभा पुरुषा लोके सततं प्रियवादिनः, अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः। अत्यन्तं प्रसिद्धः श्लोकः, प्रायः सहसा विदधीत एव एषः श्लोकः अपि बहुभिः श्रुतः पठितः स्यादेव। अतः अत्र नीतिचन्द्रिकायाम् एवं ततः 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 चित्वा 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 दत्ताः सन्ति, अन्विष्य अन्विष्य उत्तमाः श्लोकाः चिताः सन्ति, तदर्थं परीक्षार्थं सम्यक् सन्ति। सुलभाः, सुष्ठु लभ्यन्ते इति सुलभाः, अनायासेन लभ्यन्ते। के लभ्यन्ते? प्रियवादिनः। प्रियवादिनः पुरुषाः लोके सततं प्रियवादिनः, निरन्तरं प्रियं ये वदन्ति ते प्रियवादिनः। प्रिय सत्यं ब्रूयात् प्रियं ब्रूयात् इति आगतं, प्रियमेव वदन्ति ते अत्यन्तं सरलतया लभ्यन्ते। अस्मान् परितः प्रपञ्चे लोके वयं पश्यामः, किन्तु एतादृशः जनः दुर्लभः, सरलतया न लभ्यते। कः सः इत्युक्ते अप्रियस्य च पथ्यस्य वक्ता श्रोता। अप्रियं भवति किन्तु पथ्यं भवति। गुरुः स्यात्, पिता मातापितरौ स्याताम्, एवं न करणीयम् एवं करणीयम् इति पुत्रान् बोधयन्ति। कदाचित् अप्रियमेव भवति, प्रियं न भवति, किन्तु पथ्यं भवति, तद् हितं भवति। यथा रोगिणः औषधं हितं भवति, तस्य रोगं निवारयति, तथा एतेषां वचनानि, गुरोः वचनम्, आचार्यस्य तथा मातापित्रोः वचनानि कदाचित् अप्रियं चेदपि पथ्यं भवति। किन्तु ते तु वदन्ति, माता पिता आचार्य वदति। अन्ये एवं वक्तारः दुर्लभः, वक्ता श्रोता, वक्ता अपि दुर्लभः, श्रोता अपि दुर्लभः। कोऽपि एतादृशम् अप्रियं श्रोतुं न इच्छति, वक्तुमपि न इच्छति। कारणम् एतद् वदामि चेत् सः कुप्यति, पुरतः विद्यमानः जनः कुप्यति, किमर्थम् एवं वदति एषः अप्रियमिति। अतः कोऽपि वैमनस्यं कर्तुं कोऽपि न इच्छति। अतः वक्तापि दुर्लभः, श्रोतापि दुर्लभः। वक्ता वक्तारौ वक्तारः, श्रोता श्रोतारौ श्रोतारः। प्रियवादिनः तु निरन्तरं लभ्यन्ते। अतः कोऽपि अप्रियं पथ्यं वक्तुं श्रोतुं वा न इच्छति। एतादृशजनाः दुर्लभाः, प्रियवादिनः सुलभाः इत्यर्थः। अग्रे गच्छामः। 12,100तमः श्लोकः। स्वगृहे पूज्यते मूर्खः, स्वग्रामे पूज्यते प्रभुः, स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते। मूर्खः स्वगृहे मात्रं पूज्यते, कारणं तस्य गौरवं दातव्यं, सः अस्माकं गृहस्य सदस्यः अस्ति। अतः तस्य बुद्धिः नास्ति चेदपि सः गृहजनः इति मत्वा तं गौरवेण पश्यन्ति गृहजनाः। प्रभुः नायकः स्वग्रामे पूज्यते, तम् आदरेण पश्यन्ति, तस्य आदरः दीयते। ग्रामे कश्चन नायकः भवति, ग्रामप्रमुखः, तथैव स्वदेशे पूज्यते राजा, तस्य देशे सः राजा पूज्यते, तं गौरवेण पश्यन्ति। विद्वान् सर्वत्र पूज्यते। एतदपि एतादृशश्लोकाः अपि आगताः, यः एव पठितम् अस्माभिः। विद्वत्त्वं च नृपत्वं च नैव तुल्यं कदाचन, स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते इति ह्यः एव अस्माभिः पठितः श्लोकः। अत्र किञ्चित् भिन्नप्रकारेण अस्ति,
स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते। कः कः कुत्र कुत्र गौरवं प्राप्नोति इति। अतः ग्रामनायकत्वमपि मास्तु, अन्यदपि मास्तु, महाराजपदवी अपि, विद्वान् भवति चेत् अलम्। विद्या अस्ति चेत् सर्वत्र गौरवं प्राप्तुं शक्यते। अतः विद्या सम्पादनीया, विद्यायाः महत्त्वं निरूपितम्। विद्यावान् सर्वप्रदेशेषु आदरपात्रं भवति इति अर्थः। हस्तस्य भूषणं दानं सत्यं, कंठस्य भूषणं कर्णस्य भूषणं शास्त्रं, भूषणैः किं प्रयोजनं। गतेषु सप्ताहेषु एव एते श्लोकाः पठिताः इत्यतः सद्यः एव भवन्तः स्मरन्ति। दानं कथम् इत्युक्ते हस्तस्य भूषणं दानं, हस्तस्य भूषणं कङ्कणादिकं न, किन्तु दानं क्रियते चेत् शोभा, हस्तस्य शोभा भवति। तथैव सत्यवाक्यं वदामः चेत् कण्ठस्य भूषणं भवति। सत्यमेव वक्तव्यम् इति पूर्वतनश्लोके अपि आगतं, सत्यं ब्रूयात् प्रियं ब्रूयात् इति। प्रकारान्तरेण भिन्न भिन्न सुभाषितेषु ते एव विषयाः उच्यन्ते। कर्णस्य भूषणं शास्त्रं, कर्णाभ्यां श्रोतव्यं शास्त्रम्, अतः शास्त्रश्रवणमेव कर्णयोः भूषणम्, अलङ्कारः। केवलं कर्णकुण्डलधरणं न इति। भूषणैः किं प्रयोजनम्? अन्य अलङ्कार कृत्रिम साधनानि यानि सन्ति, अलङ्कार साधनानि, तेन किं प्रयोजनं? किमपि प्रयोजनं नास्ति। अतः दाने दानं करणीयम् इति तात्पर्यं, सत्यं वक्तव्यम् इति तात्पर्यं, शास्त्रश्रवणं करणीयं। दानं, सत्यकथनं, शास्त्रश्रवणम्, एते त्रयः विषयाः अस्मिन् श्लोके उक्ताः। अन्यभूषणैः, अन्य अलङ्कारैः किमपि प्रयोजनं नास्ति। एतानि त्रीणि सन्ति चेत् अलम्। अलम् इत्युक्ते पर्याप्तम् इति अर्थः। ओङ्कारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः, कामदं मोक्षदं चैव ओङ्काराय नमो नमः। ओम् इति वयं यद् वदामः, ओं नमः शिवाय इति, ओम् इति विशिष्य योगाभ्याससमयेपि ओङ्कारस्य एतद् पठनं क्रियते अथवा मननं क्रियते। एवं बिन्दुसंयुक्तम् ओङ्कारम्, ओङ्कारः अस्माकम् इच्छाः पूरयति, मोक्षं च ददाति। अत एव कामदं मोक्षदम् इति अस्ति श्लोकस्य उत्तरार्धे। कामदं मोक्षदं चैव ओङ्काराय नमो नमः। कामं ददाति इति कामदः, मोक्षं ददाति इति मोक्षदः। मोक्षं च ददाति तादृशस्य कामदाय, कामः इत्युक्ते इच्छा, इच्छापूरकस्य मोक्षदायकस्य बिन्दुयुक्तस्य, बिन्दुसंयुक्तं, तत्र उपरि अनुस्वारः अस्ति, तदर्थं बिन्दुयुक्तस्य ओङ्कारस्य ध्यानं योगिनः कुर्वन्ति। निरन्तरम् ओम् इति कथनं भवति, तपस्विनः कुर्वन्ति, योगिनः तपस्विनः। तादृश ओङ्काराय, तस्मै ओङ्काराय, चतुर्थी अस्ति, तस्मै ओङ्काराय नमो नमः। ओङ्काराय नमो नमः, नमः नमस्कारः इत्यर्थः। पुण्यदायकम् इति अत्र इदानीं वयं 14,100 श्लोकान् अपि पुनस्मरणरूपेण पूरितवन्तः, समापितवन्तः। अग्रे तु एतत् सर्वं भवन्तः जानन्ति, डौन्लोड् करणं कथं, सब्स्क्रैब् करणं सर्वम् अत्र योमा विषये अत्र अस्ति एव। संस्कृत लर्निङ्ग् प्रोडक्ट्स् किं किम् अस्ति इति, सपोर्ट् करणं चेत् कथम् इत्यादिकम् अत्र अस्ति। भवन्तः भिन्न भिन्न कोर्स् अटेण्ड् कृतवन्तः पूर्वमपि, तान् विषयान् जानन्ति, अपि च वेब्सैट् मध्ये पश्यन्तु। अस्तु, पुनस्मरण एषा प्रक्रिया समाप्ता। अद्य कश्चन समयः अस्ति, प्रायः अद्य तु अद्य 18 दिनाङ्कः अस्ति। अस्तु, 18 दिनाङ्कः अद्य। प्रायः नवम्बर् 2. सप्ताहे भवतां परीक्षा भविष्यति इति एवं चिन्तितं। नीतिचन्द्रिकायाः परीक्षा भविष्यति।
द्वितीयसप्ताहे इत्युक्ते यदा कदापि नवम अष्टम नवम दिनाङ्कान्तरं 15 पर्यन्तं यदा कदापि भवितुमर्हति। पूर्वं यथा चिन्तितं तत्र 4 उत्तराणि भवन्ति एकप्रश्नस्य, एकं भवद्भिः टिक् करणीयं, सेलेक्ट् करणीयं, तथा एव भवति, चिन्ता नास्ति तद्विषये, अत्यन्तं सरलाः भवन्ति, सर्वं पठितवन्तः सन्ति भवन्तः, एवं परीक्षा भवति। अपि च अद्य अत्र अस्माकं एतावत्पर्यन्तम् अहं चिन्तयामि प्रायः मासत्रयतः पठितवन्तः, एतद् किञ्चित् दीर्घमासीत् इत्यतः। इतोपि एका कक्षा भविष्यति आगामि सप्ताहे, समारोपः नाम समापनकार्यक्रमः। अद्य एव कर्तुं न शक्यते, एतावत् श्लोकान् अपि उक्त्वा पुनः तावत् समयः न भवति इत्यतः तत् पृथक् स्थापितं, प्रायः सर्वत्र सर्व कोर्स् मध्ये एवमेव कुर्युः। भवन्तः भवतां स्वाभिप्रायं तत्र प्रकटयितुम् अर्हन्ति। किञ्चित् योमजनानां तत्र किञ्चित् स्लैड्स् अपि ते दर्शयन्ति, सः विषयः भवति, भवतां कृते तद्दिने वक्तुम् अवसरः अस्ति। भवन्तः स्वाभिप्रायं स्व अनुभवम् अस्याः कक्षायाः, इदानीं नीतिचन्द्रिका कक्षायाः विषये कर्तुम् अर्हन्ति। महोदय, हा, लक्ष्मीनारायण सत्यं नमस्ते। नमस्ते। नमो नमः इति दुरुक्ति किमर्थम् अत्र ओङ्काराय नमो नमः इति? पुनः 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 नमस्कारः इत्यर्थः। एवमेव, पुनः पुनः नमस्कारः। विशेष एव तत्र द्विवारं नमस्कारः एवं, केवलं द्विवारं नमस्कारः इति न, पुनः पुनः नमस्कर्तव्यम् इत्यतः द्विवारम् उक्तम् इति चिन्तनीयं। कुत्रचित् भवति तथा, तत्र बाहुल्ये एतादृश विशेष विशिष्टग्रन्थेषु एवं लिखन्ति कदाचित्, किमर्थम् एवम् उक्तं, तत्र यदि बहुलता अस्ति, अधिकम् अस्ति, तदर्थम् एवम् एवम् इति व्याख्याने अधिकस्य अधिकं पुण्यम् इति एवं, अधिकं पुण्यम्। आमां, परन्तु पुण्यं पापं कियद् अभवत् इति अस्माकं बैलेन्स् अस्ति इति वयम् अवगन्तुं न शक्नुमः। सत्यम्। इदानीं बैङ्क् बैलेन्स् चेत् अस्माकं मेसेज् आगच्छति, अत्र तु मेसेज् आगच्छति, आन्लैन् अपि द्रष्टुं शक्यन्ते। आमाम्, अस्तु। अत्र सप्ताधिकशतशतं तत् व्रणते, इदानीमपि सम्यक् न कृतं। तद् उक्तम् आसीत् मया, वस्तुतः अप्लोड् तैः क्रियते, अद् वदिष्यामि महोदय। न अन्यत् कृते मया तु तद्दिने उक्तवान्। आमाम् आम् आम्, कदाचित् तदेव अभवत्, तत् कुत्रचित् भवति। भवती अद्यापि उक्तवती, किन्तु स्लैड् तदेव अस्ति किल? न न, एतत् स्लैड् किमर्थं तथा अस्ति इत्युक्ते एतत् मम यन्त्रे अस्ति, अत्र मया एतत् न कृतं, तैः तत्र तेषां तत्रापि तदेव सम्यक् न अवगतम्। अद्य तद् मयामेव अत्र करेक्षन् न कृतं, मम यन्त्रे यदस्ति तदेव अहम् अत्र उद्घाट्य दर्शयामि खलु, अतः तत् तथैव अस्ति। तेषां समीपे भवति तद् योम मध्ये, अतः ते कुर्वन्ति। मया अत्र यत् अप्लोड् कृतं तत्र दृष्ट्वा एव इदानीं वदामि। न तद् तैः तद् निष्कास्य पुनः तैः अप्लोड् करणीयं, तद् सूचयामि। अस्तु अस्तु महोदय, केवलं तद् न, इतोपि केचन सन्ति तत्र अक्षरदोषाः, समिदः इत्यत्र आसीत्, तत् कृतं वा न वा न जानामि, अहं तु उद्घाट्य न दृष्टवती। न इदानीं अन्तिमपङ्क्त्याः श्लोकाः सन्ति किल, 107 आमाम् आम्, सत्यं, तदेव उद्घाट्य इदानीं दृष्टं। तत्र नीतिचन्द्रिका स्थले तद् वेब्सैट् दृष्ट्वा तदेव लिखितमस्ति, करेक्षन् न कृतम्। अस्तु, अन्य कोऽपि समस्या नास्ति। बहुत सम्यक् पाठितवती, धन्यवादः। पूर्णिमा भगिनी, केऽपि सन्ति वा? नमस्ते आचार्य। नमस्ते महोदय। परीक्षा विषये अस्ति मम प्रश्नः। कुत्र? परीक्षा विषये अस्ति मम प्रश्नः। भवतः परीक्षा एव न आवश्यकी महोदय। न, अस्तु, मम प्रश्नः अस्ति एवं, परीक्षायां व्याकरणविषयाः सन्ति अथवा
उदाहरणं अस्मिन् श्लोके किं वदति इत्यादि इत्यादि उभयमपि भवति महोदय, उभयमपि, केवलं व्याकरणं न, उभय विषयेपि भवति। तत् कथं दातव्यमिति मया एव करणीयं, तद् उभयमपि भवति। आचार्ये, हा, यदि विषयं तत्र अन्वेषणं कर्तव्यं, कुत्र कुत्र भवति इत्यादि। तथा न, तावत् अत्र यद् न उक्तं तादृशे प्रश्नः न भवति। भवान् MBA परीक्षामेव तत्र सर्वत्र उत्तीर्य अत्र किमर्थं कष्टम् अनुभवति, एतत् सर्वं जानाति भवान्। एतत् अत्यन्तं प्राथमिकम् अस्ति। किं भवति इत्युक्ते, अस्माकं कालेज् मध्ये एवं पृच्छन्ति स्म छात्राः अपि, परीक्षायाम् इत्युक्ते कः प्रश्नः आगच्छति इति डैरेक्ट् न पृच्छन्ति, परोक्षरूपेण कीदृशाः भवन्ति प्रश्नाः इति न, सरल अत्र ये विषयाः इदानीं भावार्थः अस्ति खलु, तत् उक्तानि पदानि एव, पुनः नूतनं किमपि न आगच्छति तत्र, एतत् तावत् अत्र दत्तमस्ति एव, अतः भवद्भिः बहु अन्वेष्टव्यं नास्ति तदर्थं। स्वाध्यायनिमित्तं क्रियतां, स्वाध्यायनिमित्तं क्रियताम्। किन्तु यदि अहमेकम् उदाहरणं न, भवान् औट् आफ् 100 भवेत् न। यदि प्रश्नः एवम् अस्ति इति चिन्तयामः, साधूनां दर्शनं पुण्यम् इत्यादि एकः श्लोकः अस्ति, तत्र यदि प्रश्नः साधूनां दर्शनं किम् इति उक्ते, नैव, तद् भ्रमजनकम् उत्तरं न दीयते, यतः कदाचित् चिन्तयतु, इदानीं किं रामयोः इति वदत्, रामयोः इति एकं पदमस्ति, का विभक्तिः, किं वचनम् इति, तर् षष्ठी सप्तमी उभयमपि अस्ति, किं द्वयं लिखति चेदपि साधु भवति छात्रेण, तदस्माभिः अङ्काः देयाः तत्र। सत्यं। तथा भ्रमजनकं न दीयते, इत्युक्ते चतुर्षु एकमेव शुद्धम् उत्तरं स्यात्। तत्तु सत्यमेव, किन्तु यदि प्रश्नः एवम् अस्ति, अहम् एकम् उदाहरणम् इदानीमेव ज्ञातं मया, साधूनां दर्शनं पुण्यं, तर्हि साधूनां दर्शनं किम् इति प्रश्नः अस्ति चेत्, एक आप्शन् पुण्यम् अस्ति, अनन्तरं विमर्शनम् इत्यादि सन्ति चेत् बहु कष्टं भवति तत्र, कस्मिन् अतः तादृश सन्देहास्पदं न दीयते, तदा वयं रक्षिताः, वयं सेफ्। भवतामपि क्लेशः नास्ति। इदानीं पश्यन्तु, तत्र किमपि कश्चन परीक्षाः भवन्ति खलु, नेट् स्लेट्, तत्र सर्वत्र कदाचित् दोषाः भवन्ति, अतः ते पुनः छात्राः कोलाहलं कुर्वन्ति, अत्र अङ्कः गतः इत्यादि। एवं न भवति, अत्र चिन्ता नास्ति, किन्तु विषये अपि न भवति इति नास्ति, उभयतापि अस्ति। केवलं 50 प्रश्नेषु 14 श्लोकानां केवलं व्याकरणांशः इति नास्ति तत्र, किन्तु 4 आप्शन् यदा भवति, 4 आप्शन् अपि अत्र भावार्थे उक्तं न स्यात्, यतः अस्माभिरपि पदानि अन्वेष्टव्यानि खलु, 4 उत्तराणि दातुं पदानि आवश्यकानि, तदा अस्माभिः अन्यत् दातव्यं भवति। अस्तु अस्तु, धन्यवादः महोदय। धन्यवादः। अस्तु, अन्य कोऽपि अस्ति वा भगिनि? न भगिनि, अन्य कोऽपि हैण्ड् रैस् न कृतवन्तः। अस्तु, तर्हि धन्यवादः सर्वेभ्यः। वयम् आगामि सप्ताहे मिलामः, एकं दिनं समापनकार्यक्रमः भवति। भवानी एस् राव् भगिनी, भवानी एस् राव् इति अस्ति। नमस्ते महोदय। नमस्ते। परीक्षा विषय वा? न, जामीभिः मतिभिः जामीभिः
दीर्घ इ तत्र तत्र किमर्थं? सोदरी इत्यपि अर्थः अस्ति। कस्मिन् श्लोके आगतं भगिनि तद् स्मरति वा? अहमपि न जानामि जामीभिः अस्ति भ्रात्रा जामीभिः। आम् सत्यं स्मरामि तद् हम्म। ह्यः आगतं वा पूर्वम् आगतं वा न स्मरामि कुत्र धातुः नाम स्लैड् धातु उद्घाटयितुम् अहं पृच्छन्ती अस्मि कुत्रापि पदार्थं जामिः इति अस्ति। जामिः इति अस्ति जामिः इति अस्ति तद् मति इति अस्ति चेत् मतिभिः भवति किल, मतिभिः न भवति। जामिः इति जामीभिः किमर्थम् इति अस्ति तद् कदाचित् आर्षप्रयोगः स्यात् आर्षप्रयोगः आर्षप्रयोगः इति भवितुम् अर्हति अस्तु अहमपि तत् पदम् अत्रैव दृष्टवती तत् मम अत्र लभ्यमानं नास्ति किन्तु एतादृशम् इदानीं जयराम महोदय पृष्टवान् एतादृशप्रश्नम् अहं न ददामि चिन्तां न कुर्वन्तु पुनः बहु भ्रमजनकं बहु धन्यवादः महोदय सम्यक् वदति भवान् अस्तु तर्हि धन्यवादः मिलामः पुनर्मिलामः आगामि सप्ताहे मिलामः वयम् इदानीं अस्तु धन्यवादः सर्वेभ्यः धन्यवादः नमस्कारः।